कल्याणवृष्टिस्तवः कल्याणवृष्टिभिरिवावृतपूरिताभिर्लक्ष्मी स्वयं वरणमङ्गलदीपिकाभिः सेवाभिरम्ब तव पादसरोजमूले नाकारिकीं मनसि भाग्यवताञ्जनानाम् एतावदेव जननि स्पृहणीयमास्ते त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यतरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुधया प्लुतस्य ईशत्वभावकलुषाः कतिवा न सन्ति ब्रह्मादयः प्रतिभवम् प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ते यः पादयोस्तव सकृत् प्रणतिं करोति लब्ध्वा सकृत् त्रिपुरसुन्दरि तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजः सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृणन्ति वेदा मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे यत्संस्मृतौ यमभटादिभयं विहाय दिव्यन्ति नन्दनवने सह लोकपालैः हन्तुः पुरामधिगलं परिपूर्यमानः क्रूरः कथं न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वतमृता पृतशीतलस्य सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीर्हयोः प्रणामः किञ्च स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वे चामरे च महतीं वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकयत्त्रिपुरसुन्दरि मामनाथं त्वयेव भक्ति भरितं त्वयि बद्धतृष्णं हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमे लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानामलोकयत्त्रिपुरसुन्दरि मां कदाचित् नूनं मयापि सदृशं करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाख्यां किन्नाम दुर्लभमिह त्रिपुराधिवासे मालाकिरीटमदवारणमाननीयां स्थान्सेवते मधुमती स्वयमेव लक्ष्मीः सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानकुशलानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु नान्यम् कल्पोपसंहतिषु कल्पितताण्डवस्य देवस्य खण्डपरशोः परमेश्वरस्य पाशाङ्कुशैक्षवशरासनपुष्पबाणा सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कषोणम् भास्वत्किरीटममृतांशु कलावतं सं मध्ये त्रिकोणमुदितं परमामृतार्द्रं ह्रीङ्कारमेव तव धाम तदेव रूपं त्वन्नाम दुर्लभमिह त्रिपुरे गृणन्ति
त्वत्तेजसा परिणतं यदादिभूतं सौख्यं तनोति सरसी रुहसंभवादेः। ह्रीङ्कारत्रय संपुटेन महता मंत्रेण संदीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवितु तस्य क्षोणि भुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः। श्रीमच्छंकर भगवतः कृतौ कल्याणवृष्टिस्तवः।